नारायणीयं दशकं 27 दैत्यपुरा कश्चन दुर्गमाख्यः प्रसादितात् पद्मभवात् तपोभिः अवैदिकं वैदिकमप्यगृह्णान् मन्त्रं समस्तं दिविषज्जयैषी वेदे गृहीतेदिति जेन विप्राः श्रुतिस्थिरा विस्मृतवेदमन्त्राः सान्ध्यानि कर्माणि अपि नैव चक्रुः क्षितिस्त्ववेदादयना बभूव कृतेषु मन्त्रेषु अखिलेषु पूजा यज्ञादिभूमौ न कृतं मनुष्यैः सुरा अशक्ता तदलाभखिन्ना दैत्येन युद्धे बलिना जिताश्च त्यक्त्वा दिवं ते गिरिगह्वरेषु निलीय वर्षाणि बहूनि निन्युः वृष्टेरभावात् तरणी च शुष्क जलाशया तर्षनि पीडिता भूत् सर्वे तृषार्ताश्च हिमाद्रिमेत्य त्वां ध्यानपूजानुतिभिर्भजन्तः प्रसादयामासुरनेककोटिब्रह्माण्डकर्त्रीम् अखिलार्तिहन्त्रीं दृष्टा दयाद्राक्षिचिता त्वमेभिः कृपाश्रुवर्षैर्नवरात्रमूर्व्यां जलाशयान् पूर्णजलांश्च कर्त जनाशताक्षेद्यविधां ददुस्ते क्षुत्पीडितानां च चराचराणां सर्वत्र नानाविधमन्नमिष्टं स्वादूनि मूलानि फलानि चादाः शाकम्भरी ते प्रतिता ततो भूः दैत्यस्तु विज्ञाय समस्तमस्त्रशस्त्रैः ससैन्यैः प्रकरन् वपुस्ते रणाङ्गणे सायकविद्धगात्रः सशब्दमूर्व्यां तरुवत्पपात स चासुरात्मा खलु वेदमन्त्रान् चिरं पठन्स्त्वामभिवीक्षमाणाः गतायुराविश्य परात्मनि त्वयि अवापमुक्तिं मिषतां सुराणां वेदान्हुतानाब्जभवानने त्वं पुनश्च निक्षेप्य जगत्सुरक्षां कृत्वानुता देवगणैर्नरैश्च तुष्टातिरो भूकरुणार्द्रनेत्र भक्तस्य वै दुर्गतिनाशिनी त्वं सुखप्रदा दुर्गमहन्त्री मातः दुर्गेति नाम्ना विदिता च लोके विचित्ररूपास्तव देवी लीला कोऽप्यस्ति चित्ते मम दुर्गमोऽयं ज्ञातस्त्वया नैव मया तु देवी यः सन्ततं द्रुह्यति मेधमाशु संहृत्य मां रक्ष नमो नमस्ते नित्यानन्दकरे वराभयकरे सौन्दर्यरत्नाकरे निर्धूता किल घोरपापनिकरे प्रत्यक्षमाहेश्वरी प्रालेयाचलवंशपावनकरे काशीपुराधीश्वरे भिक्षां देहि कृपावलम्बनकरे मातान्नपूर्णेश्वरी अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्ध्यर्थं भिक्षां देहि च पार्वती माता च पार्वती देवो पिता देवो महेश्वरः बान्धवा शिवभक्ताश्च स्वदेशो भुवनत्रयम् सौवर्णसिंहासनसंस्थितां शिवां त्रिलोचनां चन्द्रकलावतंसिकां शूलं कपालं निज वामहस्तयोः तदन्ययोः खड्गमभीतिमुद्रिकां पाण्योर्ददानां मणिभूषोज्ज्वलां सुवाससम्माल्यविलेपनाञ्चितां प्रसन्नवक्त्रां परदेवतामुदा ध्यायामि भक्त्या वनशङ्करीम्
ततश्यतेन नेत्राणां निरीक्षिष्यामि यन्मुनीन् कीर्तयिष्यन्ति मनुजाः शताक्षीमिति मां ततः ततोऽहमखिलं लोकम् आत्मदेहसमुद्भवैः भरिष्यामि सुराशाकैः आवृष्टे प्राणधारकैः शाकम्भरीति विख्यातिं तदा यास्याम्यहं भुवि तत्रैव च वदिष्यामि दुर्गमाख्यं महासुरम् सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। जय आदिपराशक्ति की जय।